नमस्ते प्रिय प्रेक्षक अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः ज्ञानकर्मसन्न्यासयोगमिति चतुर्थ अध्यायात् समुद्धृतः 12तमः श्लोकः अहमत्र पठामि। काङ्क्षन्तः कर्मणां सिद्धिं यजन्ते इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा। अतः श्लोकस्य पदच्छेदः काङ्क्षन्तः कर्मणां सिद्धिं यजन्ते इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिः भवति कर्मजा। अनन्तरं श्लोकस्य अन्वयः इह कर्मणां सिद्धिं काङ्क्षन्तः देवताः यजन्ते हि मानुषे लोके कर्मजा सिद्धिं क्षिप्रं भवति। अन्ते श्लोकस्य सारांशश्च सगुणरूपेण ईश्वरोपासनायाः प्रयोजनस्य स्वभावं भगवान् कृष्णः अर्जुनं प्रति उपदिशति। लोकेऽस्मिन् कर्मफलकाङ्क्षिणः जनाः भक्ताः कर्मफलं शीघ्रमेव गच्छति इति जानन्तः देवान् उपासते। धन्यवादः।